तन्तुवो जलश्यामाः शार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। काव्य प्रकाशे विचार्यमानम् आसीत् यत् सम्बन्धान्तरमूलायपि लक्षणा भवति। तत्र अन्ये के प्रसिद्धाः सम्बन्धाः सन्ति एतद्विषये तत्र उक्तं क्वचित् तादर्थ्यात् उपचारः भवति यथा इन्द्रार्थास्थूणा इन्द्रः इति। एवं क्वचित् स्वस्वामी भाव संबंधात् लक्षणा भवति यथा राजकीयः पुरुषः कश्चित् गच्छति तस्मिन् राजसंबंधिनी पुरुषे राजा इति पदस्य प्रयोगः भवति कि राजा पुरुषः गच्छति अथवा राजा गच्छति। अत्र राजपदेन तत्संबंधी एव अर्थः लक्षणया बोध्यते। अतः राजसंबंधी पुरुषः इत्येव बोधः लक्षणा प्रयोज्यः भवति, किन्तु तत्र प्रयोजनत्वेन पुरुषे राजनिष्ठः प्रतापः, अनुल्लंघनीया आज्ञा इत्यादयः धर्माः पुरुषे व्यंजनया बोध्यन्ते। अतः स्वस्वामी भाव संबंधात् क्वचित् लक्षणा भवति। एतस्य उदाहरणं राजा पुरुषः इति अस्ति। क्वचित् अवयवावयवी भावात् लक्षणा भवति। अन्यस्य शब्दस्य अन्यस्मिन् अर्थे प्रयोगः भवति। यथा हस्तः यः भवति स तु स्कन्धात् आरभ्य अंगुलीपर्यन्तः यः भागः स एव हस्तपदस्य वाच्यार्थः वर्तते। तत्र अंगुलीप्रभृतयः अवयवाः भवन्ति, हस्तः अवयवी भवति। अतः हस्तस्य अवयवः यः वर्तते अग्रभागः, तस्मिन् अग्रभागे एव कदाचित् हस्तशब्दस्य प्रयोगः भवति। अयं हस्तः। अत्र हस्तशब्दस्य अवयवी रूपः अर्थः बाधितः, अतः अग्रभागरूपः अवयवः लक्षणया बोध्यते। अवयवावयवी भाव संबंधात् यत्र लक्षणा प्रवर्तते तस्य उदाहरणं वर्तते हस्तः, अग्रभागः अर्थात् करतलं हस्तः इति। तदेव उक्तं क्वचित् अवयवावयवी भावात् यथा अग्रहस्ते इति। अत्र अग्रमात्रे अवयवे हस्तः इति प्रयुज्यते शब्दः। क्वचिच्च तात्कर्म्य संबंधात् लक्षणा भवति। यथा अतक्षा तक्षा
तक्षण शब्दस्य अर्थः वर्तते जाति विशिष्टः कश्चन पुरुषः। तक्षण शब्दस्य अर्थः भवते वर्धकिः काष्ठकारः इति। तक्षण शब्दस्य मुख्यार्थः वर्तते जाति विशेषावच्छिन्ने वर्धकी पदवाच्यः यः जाति विशेषावच्छिन्नः पुरुषः तस्मिन्नेव हस्तपदं संकेतितं वर्तते। तो यह तक्षा नास्ति तक्ष भिन्नः वर्तते यथा गोपालादिः। कश्चित् गोपालः यत्र तक्षत्व जातिः नास्ति गोपालत्व जातिः वर्तते स गोपालः यदा कदाचित् तक्षण कर्म करोति काष्ठच्छेदनादि रूपं कर्म करोति तदा तस्मिन् गोपाले तक्षण इति शब्दस्य प्रयोगः भवति कि तक्षा गोपालः। अत्र तक्षण शब्दस्य मुख्यार्थः यः वर्धकी वर्तते तत्र कर्म भवति तक्षणं काष्ठच्छेदनं काष्ठकर्तनं। तदेव कर्म गोपालेपि वर्तते। अतः अत्र तात्कर्म्य संबंधेन लक्षणा तक्ष भिन्ने अर्थे प्रवृत्ता वर्तते। लक्षणया तक्ष भिन्नः अर्थः बोध्यते वर्धकी भिन्नः अर्थः। तात्कर्म्य संबंधात् अर्थात् अयं वर्धकी सदृशः वर्तते। तदेव उक्तम यथा अतक्षा तक्षा। एवं अत्र मम्मटेन केचन प्रसिद्धाः संबंधाः सूचिताः यान संबंधान् आश्रित्य लक्षणा भवति। प्रसिद्धाः संबंधाः तत्र संगृहीताः सन्ति अन्यत्र भर्तृमित्रेण अपि संगृहीताः एवं च परमलघुमंजूषायां नागेशभट्टेनापि एते संबंधाः संगृहीताः सन्ति। तत्र उक्तं वर्तते यत् सा लक्षणा तात्स्थ्यादि संबंध हेतुका भवति। अर्थात एते संबंधा भवन्ति तात्स्थ्यं ताद्धर्म्यं तत्सामीप्यं तत्साहचर्यं तादर्थ्यं चेति। तत्र पंच संबंधाः प्रसिद्धाः वर्तन्ते। तात्स्थ्यं नाम आधाराधेय भाव रूपः यः संबंधः भवति यथा मंचाः सन्ति तो मंचस्थाः पुरुषाः सन्ति इत्यत्र तात्स्थ्यात् आधाराधेय भाव संबंधात् लक्षणा भवति। एवं ग्रामः पलायितः तो ग्रामः न पलायितः ग्रामस्थाः पुरुषाः पलायिताः अर्थात ग्रामस्थः कश्चन पलायितः। तो अत्र ग्रामपदस्य ग्रामस्थे
मंचपदस्य मंचस्थे लक्षणा तात्स्थ्य संबंधात् भवति। ताद्धर्म्यात् तत्र सादृश्यात् भवति, यथा सिंहो मानवकः गौरवाहिकः इत्यादि उक्तम् एव। और तत्सामीप्यात् तस्य मुख्यार्थस्य सामीप्यात् गंगायां घोषः इति प्रसिद्धम् एव। साहचर्यात् लक्षणा भवति, यथा यष्टिः प्रवेशय। यष्टि साहचर्यं पुरुषेषु वर्तते सन्यासीषु, अतः यष्टि साहचर्येण अत्र तद्विशिष्टाः सन्यासिनः लक्ष्यन्ते। तादर्थ्यात् इत्यस्य उदाहरणं तु स्थूणा इन्द्रः इति दत्तम् एव। एवं पंचसंबंधाः प्रसिद्धाः सन्ति। एभिः लक्षणा भवति, अन्येपि संबंधाः भवितुम् अर्हन्ति, किन्तु येन केनापि प्रकारेण एतेषु एव अन्येषां संबंधानाम् अंतर्भावः कर्तुं शक्यते। इत्थं लक्षणा भेदेन सह निरूपिता। तर्हि लक्षणायाः कियन्तः भेदाः जाताः, कियन्तः प्रकाराः जाताः इति अग्रिमेन ग्रंथेन प्रतिपाद्यते। लक्षणा तेन षड्विधा, षट् प्रकारा लक्षणा भवति। कथं तवृत्तौ लिख्यते आद्य भेदाभ्याम सह। त आद्यौ भेदौ स्तः उपादान लक्षणा लक्षण लक्षणा च। तो द्वौ भेदौ पुनश्च सारूपायाः द्वौ भेदौ साध्यवसानायाश्च द्वौ भेदौ इति चत्वारः भेदाः। तत्र सारूपायाः द्वौ भेदौ गौणी सारूपा, शुद्धा सारूपा। साध्यवसानायाः अपि द्वौ भेदौ शुद्धा साध्यवसाना, गौणी साध्यवसाना च। एवं आद्य भेदाभ्याम सह लक्षणायाः षट् प्रकाराः जाताः। उपादान लक्षणा इति प्रथमः प्रकारः, लक्षण लक्षणा इति द्वितीयः प्रकारः, गौणी सारूपा लक्षणा इति तृतीयः प्रकारः, गौणी साध्यवसाना लक्षणा इति चतुर्थः प्रकारः, शुद्धा सारूपा लक्षणा इति पंचमः प्रकारः, शुद्धा साध्यवसाना लक्षणा इति षष्ठः प्रकारः। एवं आद्य भेदाभ्याम सह लक्षणायाः षट् प्रकाराः षट् भेदाः प्रतिपादिताः सन्ति। तत्र उपादान लक्षणायां लक्षण लक्षणायां च कारणभूतः यः भवति मुख्यार्थ लक्ष्यार्थयोः संबंधः, स संबंधः वास्तवः भवति, यथार्थः भवति। यथा कुन्ताः प्रविशन्ति इत्यत्र कुन्तपदार्थस्य पुरुषपदार्थेन सह संयोगरूपः संबंधः वास्तवः वर्तते। एवं
गंगायां घोषः इत्यादौ प्रवाहादिरूपस्य वाच्यार्थस्य तटादिरूपेण वाच्यार्थेन संबंधेन वाच्यार्थेन सह सामीप्यादिरूपः संबंधः वास्तवः वर्तते। किंतु अत्र यत्र गौणीसारूपालक्षणा भवति गौणीसाध्यवसाना भवति तत्र वास्तवः संबंधस्तु न भवति। यथा गौरवाहिकः इत्यत्र गोपदार्थः बाहिकपदार्थात् अत्यंत भिन्नः एवं बाहिकपदार्थोऽपि गोपदार्थात् अत्यंत भिन्नः भवति। अत्र तु साधारण गुणद्वारा संबंधः तत्र कल्प्यते भवति। अतएव विवरण टीकायां लिखितम् अस्ति यत् वस्तुभूतेन मुख्यार्थ संबंधेन वस्तुभूतस्य अर्थस्य मुख्यार्थेन सह लक्षणा उपादानं वर्तते। अर्थात या लक्षणा वास्तवं संबंधम आश्रित्य मुख्यार्थेन विशिष्टम अर्थम लक्षयति उपस्थापयति सा उपादानम उच्यते, सा उपादान लक्षणा अस्ति। किंतु या लक्षणा वास्तवमेव संबंधम आश्रित्य मुख्यार्थरहितं केवलं लक्ष्यार्थमेव उपस्थापयति सा लक्षणा वर्तते। अतएव उक्तं मुख्यार्थ परिहारेण लक्षणं भवति, अर्थात लक्षणा भवति। वास्तव संबंध मूलया लक्षणया मुख्यार्थरहितः लक्ष्यार्थः उपस्थाप्यते। गौण्यां सारूपायां साध्यवसानायां च संबंधः साधारण गुण मूलकः सादृश्य रूपः तत्र भवति। तत्र सादृश्य विशिष्टं लक्ष्यते। यथा गौरवाहिकः इत्यत्र गोसदृशः इति गोसादृश्य विशिष्टः अर्थः लक्ष्यते बाहिकादि रूपः। गो शब्देन तत्र लक्षणया गोसादृश्येन बाहिकः उपस्थाप्यते। बाहिकत्वेन तु बाहिकः बाहिक शब्देन एव उपस्थाप्यते। किंतु यत्र सादृश्यं न भवति, उपमानवाचकं पदं न भवति, तत्र शुद्धा लक्षणा भवति सारोपा साध्यवसाना। गौण्यां तु उपमानवाचके एव पदे लक्षणा भवति। उपमानवाचकं पदं तत्र सादृश्य विशिष्टम अर्थम लक्षयति। किंतु उपमान भिन्नं पदं शुद्धायां भवति। सा सारूपा भवतु शुद्धा अथवा साध्यवसाना। यथा आयुर्घृतम् इत्यत्र आयुः उपमानवाचकं नास्ति, अपितु कार्यवाचकं वर्तते। ततः आयुषः कारणं घृतम् इति बोधः भवति। इत्थं लक्षणा षड्विधा वर्तते।
साहित्य दर्पणे तु अशीतिः भेदाः लक्षणायाः प्रतिपादिताः सन्ति। तत्र रूढ़ि प्रयोजन मूलकः प्रकारः अर्थात रूढ़ि प्रयोजन मूलकाः प्रकाराः अत्र गणिताः न सन्ति। रूढ़ि प्रयोजनं च कारणं वर्तते लक्षणायाः। तो रूढ़ि प्रयोजन मूलक भेदाः मम्मटेन अत्र न दर्शिता एवं लक्षणा तेन षड्विधा इति तेन प्रोक्तम्। इतः अग्रिमः ग्रन्थः वर्तते। तत्र प्रतिपाद्यते यत् रूढ़िमूला या लक्षणा भवति तत्र कश्चन व्यङ्ग्यार्थः न भवति, किन्तु प्रयोजनमूला या लक्षणा वर्तते तत्र तु प्रयोजनरूपः अर्थः व्यङ्ग्यः भवति। अतः व्यङ्ग्यसहिता लक्षणा प्रयोजनवती लक्षणा अस्ति, व्यङ्ग्यरहिता लक्षणा रूढ़िलक्षणा वर्तते इति उच्यते। व्यङ्ग्येन रहिता रूढौ सहिता तु प्रयोजने इति। एवं एका लक्षणा अस्ति अव्यङ्ग्या, अर्थात रूढ़ि लक्षणा अव्यङ्ग्या वर्तते, और एवं प्रयोजन मूला लक्षणा सव्यङ्ग्या अस्ति। अत्र मम्मटेन सूच्यते यत् प्रयोजनं यत् वर्तते शैत्यपावनत्वादि रूपं प्रयोजनं तत्तु व्यञ्जना व्यापारेणैव उपस्थाप्यं भवति, बोध्यं भवति। अतः उच्यते प्रयोजनं हि व्यञ्जन व्यापार गम्यमेव। व्यञ्जनेनैव व्यापारेण गम्यं मने बोध्यं प्रयोजनं भवति। एवं व्यङ्ग्य सहिता या वर्तते लक्षणा तत्र व्यङ्ग्यं भवति, व्यङ्ग्यार्थः भवति प्रयोजनम्। तद् प्रयोजन रूपं व्यङ्ग्यं द्विधा भवति, गूढ़म् अगूढ़ं च। तो गूढ़ं व्यङ्ग्यं तद् भवति यत् सहृदयेनैव बोद्धुं शक्यते। सहृदय मात्र बोध्यं व्यङ्ग्यं गूढ़म् अत्र उच्यते। अगूढ़ं तु सर्वजन वेद्यं भवति। यत् व्यङ्ग्यं सर्वैः अपि ज्ञातुं शक्यं तत् अगूढ़म् उच्यते। तच्च गूढ़म् अगूढ़ं वा। क्वचित् व्यङ्ग्यं गूढ़ं भवति, क्वचित् अगूढ़ं भवति। तच्च इति कारिकायां वर्तते, तस्य विवरणं वर्तते। तच्च इति व्यङ्ग्यं, तत्पदेन अत्र व्यङ्ग्यं ग्राह्यम्। गूढ़ व्यङ्ग्यस्य उदाहरणं दीयते। गूढ़ं यथा मुखं विकसितस्मितं वसितवक्रिमप्रेक्षितं समुच्छलितविभ्रमा गतिरपास्तसंस्थामतिः उरोमुकुलितस्तनं जघनमंसबन्धोद्धुरं
बतेन्दुत बतेन्दुवदनातनौ तरुणिमोद्गमो मोदते। कस्याश्चित् नायिकायाः तारुण्यस्य यौवनस्य प्रादुर्भावः अत्र पद्ये वर्णितः। यौवनं यदा प्रादुर्भवति तदा नायिकायाः शरीरस्य केचन ये अवयवाः सन्ति तत्र किं किं परिवर्तनं भवति तदत्र प्रतिपादितं वर्तते। छन्दः अत्र भवति पृथिवी छन्दः। अत्र नानावाक्यानि सन्ति। तत्र एकं वाक्यं भवति मुखं विकसितस्मितम्। अत्र अस्ति इति क्रियापदं स्वयं अध्याहरणीयं भवति। नायिकायाः मुखं कीदृशं वर्तते तो विकसितस्मितम्। विकसितं वर्तते स्मितं मंदहास्यं यस्य अथवा यस्मिन् तादृशं नायिकायाः मुखं वर्तते। नायिकायाः मुखे स्मितं विकसितं भवति। अत्र विकसित शब्दस्य प्रयोगः स्मितस्य विशेषणत्वेन कृतः अस्ति। विकसित शब्दः यः भवति स विकसित शब्दः पुष्पे प्रयुज्यते। विकसित शब्दस्य विकासवद् रूपः यः वर्तते स वस्तुतः पुष्पे संगच्छते। विकसितं पुष्पं पुष्पं विकसितं भवति। विकसित पदेन बोध्यः विकास रूपः धर्मः पुष्पे संभवति। विकास धर्मस्य संबंधः अत्र अमूर्ते स्मिते बाधितः वर्तते। अतः विकसित शब्दस्य विकास रूपः अर्थः विकासवद् रूपः वा मुख्यार्थः बाधितः। अतः अत्र लक्षण प्रवर्तते। तत्र पुष्पं यत् विकसितं भवति तत्र सच्छवित्वं भवति। एवं मुकुलिते पुष्पे विकसिते पुष्पे विस्तारः भवति। विस्तारित्वं तत्र धर्मः वर्तते। अतः अत्र स्मितं पुष्पवत् सुंदरम अस्ति। विकसितं स्मितं स्मितं विस्तीर्णं वर्तते। स्मितं यत् अस्ति तत् अधिकं वर्तते इति लक्ष्यार्थः भवति। स्मितं विकसितम् अस्ति अर्थात स्मितं अधिकं जातं विस्तीर्णं जातं एवं सुंदरं स्मितम् अस्ति। अतः सुंदरं स्मितं यस्मिन्
विस्तीर्णं स्मितं यस्मिन् तादृशं तस्याः मुखं वर्तते इति लाक्षणिकः बोधः भवति। विकासरूपः धर्मः पुष्पे अस्ति, एवं विकासेन समानाधिकरणाः धर्माः पुष्पे के भवन्ति? तत्र सौरभं भवति, सुगन्धः भवति पुष्पे, एवं च पुष्पे हृद्यत्वं भवति, रमणीयत्वं भवति। तो पुष्पगताः ये हृद्यत्व सुगन्धित्वादयः धर्माः सन्ति ते यत्र व्यङ्ग्याः सन्ति ते यत्र स्मिते प्रतीयन्ते। अर्थात स्मितम् अति हृद्यं वर्तते, अति विस्तीर्णं वर्तते, एवं सौरभवत् वर्तते। अर्थात नायिकायाः मुखं सौरभवत् सुगन्धी वर्तते, अतः स्मितेऽपि सुगन्धः तत्र आगच्छति। वस्तुतः यत्र हृद्यत्वं रमणीयत्वं यः धर्मः स एव स्मिते प्रतीयते। ततः एतादृशः यः व्यङ्ग्यार्थः वर्तते कि पुष्पधर्माः स्मिते सन्ति, हृद्यत्वसुगन्धित्वादयः, एतादृशः यः व्यङ्ग्यार्थः स सर्वैः बोद्धुं न शक्यते। सहृदयैकमात्र विद्यः अयं धर्मः अस्ति। अतः अत्र व्यङ्ग्यं हृद्यत्वादिरूपं यत् व्यङ्ग्यं वर्तते तत् गूढम् अस्ति। अग्रिमं वाक्यं वर्तते वसितवक्रिव प्रेक्षितम्। तत्र प्रेक्षितं यत् अस्ति, नायिकायाः दर्शनं यद् भवति तद् दर्शनं कीदृशं वर्तते? प्रेक्षितं तो वसितवक्रिम। वक्रस्य भावः वक्रिमा। वक्र शब्दात् इमनिच् प्रत्ययः कृतः वर्तते। तो वसितः वसे कृतः अस्ति वक्रिमा, येन तादृशं प्रेक्षितं वर्तते, दर्शनं वर्तते। नायिका कुटिलं पश्यति, तिर्यक् नेत्रेण पश्यति यौवनारम्भे सति। अत्र वक्रिम वशकर्तृत्वं प्रेक्षिते उक्तम्। प्रेक्षितं नाम क्रिया वर्तते, दर्शनं क्रिया वर्तते। तो दर्शन रूपा या क्रिया वर्तते सा तो अचेतना अस्ति। तत्र वक्रतायाः वशीकरणकर्तृत्वं न संभवति। अतः मुख्यार्थबाधः जातः। वसित शब्दस्य एवं वाच्यार्थः अत्यंत तिरस्कृतः वर्तते। यथा विकसित शब्दस्यापि विकास रूपः अर्थः अत्यंत तिरस्कृतः अस्ति, यतो हि स्मिते तस्य संबंधः नास्ति। अतः एतादृशे स्थले अत्यंत तिरस्कृत वाच्यध्वनिः भवति। तथैव अत्रापि
एवं भवति वसित शब्दः असंभवत् स्वार्थः अत्र वर्तते। वशीकरणं नाम चेतनधर्मः, स चेतनधर्मः प्रेक्षिते बाधितः। अतः वसित शब्देन अत्र लक्षणया अधीन रूपः अर्थः लक्ष्यते, अर्थात वक्रिमा अधीनः वर्तते, यस्य तादृशं प्रेक्षितम् अत्र अस्ति। एवं यः वशे भवति स स्वामिनः मुखं प्रेक्षते, स्वामिनः अनुसरणं करोति, तथा यत्र तदनुसरणं कदापि अन्यत्र सद्भावस्य अभावः व्यङ्ग्यार्थः वर्तते। प्रेक्षिते वक्रिमा सततं भवति, यतो हि प्रेक्षितस्य अधीनः वर्तते वक्रिमा, वक्रत्वं। तो वक्रत्वस्य सदा सद्भावः वर्तते, यह हि अधीनः भवति स तस्य अनुसरणं करोति। यदापि नायिका क्वचित् पश्यति तदा तत्र वक्रता अनुसरत्येव। यथा अधीनः सेवकः स्वामिनम् अनुसरति, तथैव वक्रत्वं वक्रिमा वा प्रेक्षितम् अनुसरति। वक्रिमणः योगः नित्यः वर्तते प्रेक्षितेन। एवं वक्रतायाः नित्यसम्बन्धः अत्र प्रयोजनत्वेन बोध्यते। वाच्यार्थः वर्तते प्रेक्षितं वक्रिम वशीकरण कर्त्री अस्ति, एतद् बाधितं ततः जातम् अधीन वक्रिम प्रेक्षितं वर्तते। वक्रिमा प्रेक्षितस्य अधीनः अस्ति इति लक्ष्यार्थः। वसित शब्दस्य अधीन रूपः अर्थः लक्ष्यार्थः जातः, परतंत्र रूपः अर्थः लक्ष्यार्थः जातः। व्यङ्ग्यार्थः वक्रिमायाः सर्वथा प्रेक्षितस्य अनुसरणम् अस्ति। तो प्रेक्षितानुसरण रूपः वक्रिम्णा प्रेक्षितस्य अनुसरण रूपः, अथवा वक्रिम्णः प्रेक्षितेन सह नित्य संबंध रूपः यः व्यङ्ग्यार्थः वर्तते स सहृदयेनैव वेद्यः, अतः स गूढ़ः वर्तते। द्वितीयं वाक्यं वर्तते वसित वक्रिम प्रेक्षितम् इति। अग्रे वर्तते समुच्छलित विभ्रमा गतिः। नायिकायाः या गतिः अस्ति, गमनम् अस्ति, सा गतिः कीदृशी अस्ति तर्हि उच्यते समुच्छलित विभ्रमा। तो सम्यक रूपेण उच्छलिताः सन्ति, अतिशयेन प्रादुर्भूताः सन्ति, विभ्रमाः हावभावाः हावभेदाः, यस्यां तादृशी गतिः अस्ति। विभ्रम शब्दः यत्र यः वर्तते तस्य अर्थः हावः वर्तते। हावभावादयः तत्र ग्रहीतुं शक्यन्ते। तो एते यदा नायिका यदा चलति
तदा तस्य गत्या तस्य हावाः भावाश्च व्यज्यन्ते प्रतीयन्ते, अतः कथयति तस्याः गतेः एते विभ्रमाः उच्छलन्ति मन्ये। तो समुच्छलिताः विभ्रमाः यस्याः सा एतादृशी गतिः अस्ति। समुच्छलन क्रिया द्रव पदार्थे भवति, यथा जलम भवति, तो जलम समुच्छलति। घटे यदि जलम अधिकम भवति तर्हि समुच्छलति। तो समुच्छलित शब्दस्य बोध्यः यः समुच्छलन क्रियारूपः धर्मः वर्तते, स धर्मस्तु द्रव पदार्थ वृत्तिः अस्ति। अमूर्ते विभ्रमे स न संभवति, अतः मुख्यार्थ बाधः जातः। अतः समुच्छलित शब्देन अत्र निरतिशय प्रादुर्भाव रूपः अर्थः लक्ष्यते। समुच्छलिताः अर्थात अतिशयेन प्रादुर्भूताः भवन्ति विभ्रमाः, यस्याः तादृशी गतिः वर्तते। यतः विभ्रमाः अतिशयेन प्रादुर्भूताः भवन्ति, अतः अत्र लक्ष्यार्थः जातः अति प्रादुर्भूत विभ्रमाशा गतिः वर्तते। जलम सरसम भवति, अतः समुच्छलन समानाधिकरणः यः रसरूपः धर्मः वर्तते, रसवद् भवति जलम। तत् रसवत्वं गतौ बोध्यते, अर्थात गतिः सरसा वर्तते। रसाभिव्यंजिका गतिः वर्तते, श्रृंगारं सा व्यनक्ति। एवं अत्र गतौ सरसत्वं वर्तते इति सरसत्वरूपः यः मुख्यार्थः अस्ति, स मुख्यार्थः सहृदयेनैव बोद्धुं शक्यते। हावभावाः अधिकं समुच्छलन्ति, अतः हावभावव्यञ्जकत्वात् गतौ मनोहारित्वम् अपि व्यङ्ग्यं भवति। इत्थम् अत्र समुच्छलन रूपेण वाच्यार्थेन बाहुल्यम् अतिशय रूपः, अतिशय प्रादुर्भाव रूपः अर्थः लक्ष्यते। एवं च सरसत्वं सकल मनोहारित्वं च व्यङ्ग्यं भवति। तो समुच्छलित विभ्रमा गतिः अस्ति। एवं अपास्थ संस्था मतिः, तस्याः मतिः कीदृशी अस्ति तर्हि उच्यते अपास्ता त्यक्ता संस्था मने स्थितिः यया सा नायिकायाः मतिः बुद्धिः या वर्तते, सा संस्थां स्थितिं स्थिरतां त्यक्तवती। तो अपास्ता संस्था यया तादृशी
तस्याह वर्तते मतिः वर्तते। संस्था शब्दस्य स्थिति शब्दस्य मर्यादा रूपः अपि अर्थः भवति। तो एवं मतौ मर्यादा रूपस्य अर्थस्य स्थिति रूपस्य अर्थस्य यः त्यागः तत्कर्तृत्वम् अचेतने अचेतनायां मतौ न संभवति। अतः अत्र मुख्यार्थबाधः जातः। लक्ष्यार्थः भवति मतिः चंचला वर्तते। नायिकायाः बुद्धिः पूर्वं स्थिरा आसीत्, किन्तु इदानीम् एकमेव विषयं मतिः न गृह्णाति, एक विषयाकारा तत्र मतिः न भवति इति लक्षणप्रयोज्यः अर्थः बुध्यते। मतौ चाञ्चल्यस्य यतिशयः प्रतिक्षणम् अनेक विषयग्राहित्वं च इत्यादयः धर्माः अत्र प्रतीयन्ते। एतादृशाः धर्माः ये व्यङ्ग्याः सन्ति ते व्यङ्ग्याः धर्माः सहृदये नैव बोद्धुं शक्याः सन्ति। संस्थायाः अपासनेन अधीरता लक्ष्यते बुद्धौ इत्यपि टीकाकाराः लिखन्ति कि अधीरा तस्याः बुद्धिः वर्तते, धैर्यरहिता बुद्धिः वर्तते। पूर्वं सा मुग्धतया गुरुजन सन्निधौ प्रियतमेपि मर्यादां सा स्वीकृतवती मतिः। इदानीं तु मुग्धता त्यक्ता, बुद्ध्यां मत्यां वा मुग्धतायाः त्यागः कृतः वर्तते। अनेन अनुरागातिशयः व्यङ्ग्यः भवति कि अत्यन्तम् अनुरक्ता वर्तते। तो अनुरागातिशय रूपोपि व्यङ्ग्यार्थः यत्र वर्तते स सहृदये नैव वेद्यः अस्ति। एवं अग्रिमं वाक्यं वर्तते उरो मुकुलितस्तनम्। उरः यत् वर्तते तत् कीदृशम् अस्ति? तर्हि अस्ति मुकुलितौ स्तनौ यस्मिन् एतादृशम् उरः वर्तते, वक्षस्थलं वर्तते। मुकुल शब्दस्य अर्थः भवति कुड्मलः। कुड्मलः ईषत् उन्नतः भवति। अतः मुकुलित शब्देन अत्र ईषदुन्नतरूपः अर्थः लक्ष्यते। ईषत् औन्नत्यं मुकुले भवति, कुड्मले भवति। तो मुकुलनं मुकुलितत्वं वस्तुतः कुड्मल धर्मः वर्तते, पुष्पकलिका धर्मः वर्तते। स धर्मः स्तने यत्र न संभवति, किंतु ईषदुन्नतत्वं ईषत् औन्नत्यं कुड्मलेपि भवति एवं च स्तनेपि अस्ति। अतः लक्ष्यार्थः भविष्यति ईषदुन्नतौ स्तनौ
यस्मिन् एतादृशम् उरः वर्तते नायिकायाः वक्षस्थलं वर्तते। एवं ईषदुन्नतत्वम् अत्र लक्षितं भवति। कुड्मलः विकसित पुष्पदशापेक्षया कठिनः भवति। एवं मुकुलगतं कठिनत्वं यत् वर्तते, कठोरत्वं वर्तते, तदत्र स्तने प्रतीयते। अतः वैयञ्जनिकः बोधः भवति कठोरौ स्तनौ यस्मिन् तादृशं। किंच मुकुलः कुड्मलः यः भवति स ह्रस्वः भवति, आकारेण ह्रस्वः भवति। तथैव यौवनारम्भः वर्तते यत्र, अतः ह्रस्वौ कठिनौ च स्तनौ यस्मिन् तादृशम् उरः वर्तते इत्यर्थः प्रतीयते। एवं कुड्मलगतः यः धर्मः कठोरत्वरूपः धर्मः, एवं च कुड्मलगतः यः धर्मः वर्तते ह्रस्वत्वरूपः धर्मः। एवं कुड्मलः रमणीयः भवति, अतः रमणीयत्वरूपः धर्मः। तो एते धर्माः कुड्मलनिष्ठाः एते धर्माः अत्र स्तनयोः व्यञ्जनया बोध्यन्ते। अतः एते कठोरत्वादयः धर्माः सहृदयमात्रेण बोद्धुं शक्यन्ते। पुनः अग्रे वर्तते अग्रिमं वाक्यं जघनमंसबन्धोद्धुरम्। नायिकायाः यत् वर्तते जघनं, जघन शब्देन यत्र ऊरुमूलं ग्राह्यं, तो ऊरुमूल भागः यः वर्तते स कीदृशः अस्ति, जघनं कीदृशं वर्तते, तर्हि अस्ति अंशबन्धोद्धुरम्। तो अंशानाम् अर्थात अवयवानां बंधेन, दृढ़बंधेन उद्धुरम् अस्ति। उद्धुर शब्दस्य मुख्यार्थः भवति भार वहनक्षमः। उद्गता अस्ति, ऊर्ध्वं स्थापिता अस्ति धुः भारः यस्मिन् स पुरुषः उद्धुरः उच्यते। यह भारवहनक्षमः, भारवहने समर्थः। अतः अत्र अंशबन्धेन, अंशानाम् अवयवानां दृढबन्धेन उद्धुरं वर्तते, भारवहनक्षमं वर्तते जघनम् इत्यर्थः अत्र भवति। अत्र जघनं भारं वस्तुतः न वहति, भार वहन कर्तृत्व रूपः अर्थः यत्र बाधितः वर्तते। अतः लिख्यते उद्धुर शब्दः बाधित धुरोन्मुख्य स्वार्थः उन्नतत्व साम्यात् अंश बंधवत् जघनं लक्षयति। अर्थात उद्धुर सदृशः भारवहनक्षमः कश्चन यः पुरुषः वर्तते, तत्सदृशः ऊरुमूलभागः वर्तते, जघनं वर्तते इति लाक्षणिकः अर्थः प्रतीयते। व्यङ्ग्यार्थः तत्र भवति यत् भारवहनक्षमः यः कश्चन पुरुषः उद्धुरः यः भवति, तत्र पीनत्वं भवति। तो पीनत्वधर्मः तत्र उद्धुरे भवति।
एवं भारवहन सामर्थ्यं वर्तते तर्हि एते धर्माः यत्र प्रतीयन्ते कार्य क्षमत्वम् उद्धरे पुरुषे भवति तो इदं जघनम् अपि कार्यक्षमं तो अत्र कीदृशं कार्यं तर्हि विलक्षण रति योग्यत्वम् अत्र भवति। उद्धुरे पुरुषे योग्यता भवति, भारवहन क्षमता भवति, विलक्षण रति योग्यता अत्र प्रतीयते। तत्र कैश्चित् लिख्यते यत् अत्र उद्धुरत्वेन विलक्षण रति योग्यत्वम् एव लक्ष्यते इति बालबोधिन्यां लिख्यते कि विलक्षण रति योग्यौ इति लक्ष्यार्थः भारवहन समक्षमत्वं संबंधः और रमणीयत्वं व्यंग्यम् इत्यादि रूपेण लिख्यते। अत्र नाना व्यंग्यार्थाः प्रकाशिताः विविधासु टीकासु सन्ति। एते व्यंग्यार्थाः सहृदयैकमात्र विद्या। अंतिमं वाक्यं वर्तते बत। बत इति हर्षं व्यनक्ति हर्षस्य विषयो वर्तते यत् इंदुवदना तनौ। इंदुः वदनं यस्याः या इंदुरिव वदनं यस्याः तस्याः नायिकायाः तनौ तरुणिमोद्गमः मोदते। अत्र तरुणिम्नः यौवनस्य यः उद्गमः वर्तते स मोदते हृष्यति। मुद धातोः अर्थः हर्षः वर्तते। मोदते इत्यनेन हर्ष कर्तृत्वं तरुणिमोद्गमे बोध्यते। तो यौवनस्य उद्गमः यः भवति तो यौवनोद्गमः अपि एकः क्रियारूपः अर्थः वर्तते, अचेतनः वर्तते। तो अचेतने उद्गमे हर्षस्य संबंधः न भवति। हर्षानुकूल व्यापारः तत्र न संभवति। अतः मुख्यार्थः यत्र बाधितः जातः वर्तते तर्हि अत्र मोदते इति पदेन उत्कर्षः बोध्यते। जः यत्र उत्कर्षः भवति तत्रैव हर्षः भवति। अपकर्षः यत्र भवति इति अपकृष्टे पुरुषे हर्षः न संभवति। अतः तरुणिम्नः उद्गमः मोदते अर्थात उत्कृष्टः उद्गमः वर्तते इति अर्थः अत्र भवति। हर्षितः पुरुषः आह्लादवान् भवति। एवं तरुणिमोद्गमे आह्लाद संबंधः आह्लादजनकत्व रूपः धर्मः यः वर्तते स अत्र व्यंग्यः वर्तते। तदेव लिखितम् उद्गम शब्दः बाधितो नयात्मस्वार्थः नवोद्भेद सादृश्यात् तारुण्यं लक्षयन् सर्वजनाह्लादकत्वं व्यनक्ति। तो सर्वजनाह्लादकः वर्तते तरुणिमोद्गमः। अत्र अनेके ये व्यङ्ग्यार्थाः सौरभादयः सन्ति ते सहृदयैकमात्र वेद्याः सन्ति। अतः अत्र व्यङ्ग्यं गूढ़ं वर्तते इति गूढ़व्यङ्ग्यायाः लक्षणायाः एकम् उदाहरणं यत्र प्रस्तुतं
अत्र विविधानि व्याख्यानानि तत्र बालबोधिन्याम् अन्यत्र च द्रष्टुं शक्यन्ते।